नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथा काव्यस्य पंचविंशतिकथायाः विषये आलोचनां करिष्यामः। एतस्याः पंचविंशतिकथायाः शीर्षकस्य नाम भवति एतदेव सत्यं। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। अनूपः नाम्ना कश्चन नापितः आसीत्। स च अनूपः एकदा स्वामी दयानन्दं प्रति आगच्छत्। आगत्य उवाच, भोः महास्वामिनः, अद्य कृपया भवन्तः मद्गृहं भोजनार्थम् आयान्तु इति दयानन्दः अवोचत्। अवश्यमेव। त्वं रोटिकां व्यञ्जनं च अत्र आनय। अहमत्र भोजनं करिष्यामि। नापितः पवित्रमनसा भोजनस्थालीमानीय दयानन्दस्य सम्मुखे उपस्थितोऽभूत्। दयानन्दः श्रद्धया भोजनं कुर्वन् अवदत्, तव प्रदत्तं भोजनम् अतीव स्वादिष्टमस्ति। एतस्मिन् समये केचन पंडिताः शास्त्रार्थे उपविष्टाः आसन्। ते ब्राह्मणाः युगपदुक्तवन्तः, भोः दयानन्द, त्वं किं शूद्रः अभवः? पंडितः सन् शूद्रेण कृपण्डितः पाकम् अस्नासि। दयानन्दः तान् सर्वान् पंडितान् आहूय अवोचत्, भोः मूर्खाः, एतदेव सत्यमेव यत् अहं नापितस्य रोटिकां खादामि, किन्तु अहं गोधूमपिण्डप्रस्तुतरोटिकां खादामि खलु। अस्यां रोटिकायां केवलं नापितस्य श्रद्धा एव विद्यते इति। इत्यस्मात् कारणात् अहं तस्य नापितस्य भोजनम् अखादम्। एतदेव आकर्ण्य सर्वे पंडिताः नीरवाः अभूवन्। शिक्षा संसारे श्रद्धा एव मुख्या भवति। अद्य एतावत् पर्यन्तं पंचविंशतिकथायाः विषये वयं ज्ञातवन्तः। श्वः षड्विंशतिकथायाः विषये
वयं ज्ञास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।